हरिः ॐ अम्बे अम्बिकेऽम्बालिके नमानयदि कश्चन स सत्यशवकाः सुभद्रिका काम्पीलवासिनीम् विद्युद्दावसमप्रभा मृगवती स्कन्दस्थितां भीषणां कन्याभिः करबालकेटविलसद्धस्ताभिरासेवितां हस्तैश्चक्रगदासिकेटविशिकां शापं गुणं दर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गे स्मृतां भजे। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजा परिपूर्णार्थे विलेपनार्थे चन्दनं समर्पयामि। त्वाङ्गन्धर्वागणौ स्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजा पितवान् लक्ष्मादमुच्यत। विलेपनार्थे चन्दनं समर्पयामि। अक्षन्नमे मदन्तशवप्रिया अधूगत अस्तोगत स्वभानवोऽभिप्राणविष्ठया मतिजो जान्विन्द्रते हरि। चन्दनस्योपरि अक्षतान् समर्पयामि। अहिरिव भोगैः वर्जेति बाहुञ्जायाहेतिं परिबाधमानः हस्तग्नोऽभिषवाभ्युणानि पितवान् पुमान् पुमाग्गुसं परिपातुभिषवतः नानापरिमलसौभाग्यद्रव्याणि समर्पयामि। ओखधीः प्रतिमोदत्वं भुक्पवतीः प्रसूवरीः अशवा इव सजितवरिर्भिरुदः पारैष्णवः नानाविधपत्रपुष्पं समर्पयामि। सायंकाले उपहारनैवेद्यं निवेदयामि।